सवनं सवनाति सत्क्रियाणाम् अवनीदानववैरिणां निदानम् भवति स्म मुनीषितगुणानाम् अवलम्बो भुवि गौतमाभिधानः प्रकृति परदेवता प्रपत्ति प्रभृतीनां करणेन सद्गुणानां प्रथितव्रततापसव्रजानां विकृतीनां सगुणेव निर्गुणेष्ट्याः अकृतासुरसार्थमोहनार्थं नयशास्त्रं स तु पञ्चलक्षणात्म मुहुरागमभेदकृन्मुनीन्दोरवतारस्य निमित्ततामयासीत् अधरीकृतलेखपाललोके बहुमुक्ता फलभाजि साधुवृत्ते अभवन्न विभाविताग्रभागे मुनिवंशे वसुधा सुधाशनेशाः जनकोपमकन्यकेऽन्वयेऽस्मिन् निजताताधिकनन्दने गुणौघैः अनुजातसमानपूर्वजाते भवदेको भुवि कृष्णनामधामा सदधारधरोदरे प्रसिद्धाः निरवद्या विविधा द्विजातिविद्याः स बभूव च वैणिको यथार्थं निजविद्याधरतां विधातु कामः उपदिश्य स कृष्णभूबलारेर्निजगान्धर्वकलां कलामगृह्णात् धनमौक्तिकगुच्छहारपूर्वां बिरुदानीं गुरुदक्षिणापदेशात् गुणवारिधिराविरासविद्याचन कृष्णार्यमहीसुराधिनेतुः कनकाचलनाम पुण्यनामा कनकोर्वीधृदि वा परोति धीरः उदभूदधिभूतलं द्विजेन्द्रात् हरिभूरागममौलितन्त्रभाजाम् अवदन् किल किम्मणार्यमार्या सुहृदो वेङ्कटशैलनाथनाथः अधिकृत्य स बाल्य एव शास्त्राण्यधिकं वैणिकवर्ण्यगानविद्याः नगरं विजयाख्यमध्यतिष्ठज्जननी तात सुहृज्जनाधिवासम् स्मृतिवन्निगमस्य पद्मिनीवत् दीननाथस्य मुनेररुन्धतीव रजनी सुहृदः कुमुद्वतीवन्महिला तस्य ललास गोपिकाम्बा अभजन् नृपतेर्दिनप्रदीपं स तु विश्वप्रबलप्रतापरश्मिम् दिनमण्यनिवर्तितस्य शान्त्यै स्वसमानेतरवाक्तमिश्रराशेः ध्रुवमेष दिनप्रदीपमागादहिता कीर्तितमो गुणप्रमायै गुणिनः सकल